देवा ॐ नमो भगवते वासुदेवाय ॐ नमो भगवते वासुदेवाय श्रीकृष्णाय वयं नमः। गत सप्ताहे वयं त्रयोदशः अध्याये श्लोकद्वयं दृष्टवन्तः। तत्रापि शाङ्करभाष्यं किञ्चित् अवशिष्टम् आसीत्। ततः एव वयम् आरम्भं कुर्मः। किञ्चित् शाङ्करभाष्ये किम् उक्तमस्ति इति एकवारं दृष्ट्वा वयम् अग्रे गच्छामः। क्षेत्रज्ञं चापि मां विद्धि सर्वक्षेत्रेषु भारत क्षेत्रक्षेत्रज्ञयोर्ज्ञानं यत्तज्ज्ञानं मतं मम। तस्य श्लोकस्यैव वयं विवरणं दृष्टवन्तः। वयम् अवगतवन्तः, हे भारत, सर्वक्षेत्रेषु इत्युक्ते शरीरेषु यः क्षेत्रज्ञः अस्ति अथवा क्षेत्रज्ञः अस्ति, सर्वक्षेत्रेषु सर्वशरीरेषु अपि क्षेत्रज्ञः अस्ति। तत्र यः अस्ति तस्य नाम एव क्षेत्रज्ञः। क्षेत्रं क्षेत्रज्ञः द्वयोः विषये विद्यमानज्ञानम् एव यथार्थज्ञानम् इति मम अभिप्रायः इति सामान्यः अर्थः आसीत् तस्य। अनन्तरं वयं दृष्टवन्तः, क्षेत्रज्ञं यथोक्तलक्षणं च अपि मां परमेश्वरम् असंसारिणं विद्धि इत्युक्ते जानीहि। सर्वक्षेत्रेषु यः क्षेत्रज्ञो ब्रह्मादिस्तम्भपर्यन्त अनेकक्षेत्रोपाधि प्रविभक्तः तं निरस्त सर्वोपाधिभेदं सदसदादि शब्द प्रत्ययागोचरं विद्धि इति अभिप्रायः। प्रथमतया शाङ्करभाष्ये यदुक्तं तदपि वयं दृष्टवन्तः। सर्वक्षेत्रेषु अपि तत्र यद् पूर्वमुक्तं तादृशलक्षणयुक्तं संसारचक्रस्य बाधां विना संसारचक्रात् बहिः यः परमेश्वरः अस्ति सः एव क्षेत्रज्ञः इति अवगच्छतु इति। यः ब्रह्मतः आरभ्य तृणपर्यन्तं विभिन्नेषु रूपेषु क्षेत्रेषु इत्युक्ते उपाधिषु भिन्नभिन्नरूपेण दृश्यमानः अस्ति, सः एव क्षेत्रज्ञः। विविध क्षेत्रेषु ब्रह्मतः तृणपर्यन्तं विद्यमान भिन्न वैविध्यपूर्ण क्षेत्रेषु यः तिष्ठति सः एव क्षेत्रज्ञः। सः कीदृशः? सर्व उपाधि भेदतः अपि अतीतः अस्ति। सः अस्ति अथवा नास्ति इत्यादि पदैः तस्य अवगमनं न भवति इत्यादि एव प्रथमं भगवत्पादैः भाष्यं कृतं। क्षेत्रज्ञम् इत्युक्ते
कः इति यथोक्तलक्षणं च अपि मां परमेश्वरम् असंसारिणं विद्धि जानीहि सर्वक्षेत्रेषु। तो कुतः परमेश्वरं कथं जानीहि? सर्वक्षेत्रेषु ब्रह्मादिस्तंभपर्यन्तम् अनेकक्षेत्रोपाधि प्रविभक्तः तं निरस्तसर्वोपाधिभेदं सदसदादि शब्द सत् अथवा असत् अस्ति अथवा नास्ति इति वक्तुं न शक्यते। तादृशं क्षेत्रज्ञं विद्धि इति अभिप्रायः। अनन्तरमपि शाङ्करभाष्ये वदति, हे भारत, यस्मात् क्षेत्रक्षेत्रज्ञ क्षेत्रम् अथवा क्षेत्रज्ञः क्षेत्रक्षेत्रज्ञेश्वर याद क्षेत्रक्षेत्रज्ञेश्वर याथात्म्य व्यतिरेकेण न ज्ञानगोचरम् अन्यत् अवशिष्टम् अस्ति। तस्मात् क्षेत्रक्षेत्रज्ञयोः ज्ञेयभूतयो तत् ज्ञानम्। क्षेत्रक्षेत्रज्ञौ येन ज्ञानेन विषयीक्रियते तद् ज्ञानं सम्यक् ज्ञानम् इति मदम् इति अभिप्रायः मम ईश्वरस्य अथवा विष्णोः। भगवतः अभिप्रायः कः अस्ति इति वदति। क्षेत्रं क्षेत्रज्ञः क्षेत्रक्षेत्रज्ञयोः ज्ञानं क्षेत्रक्षेत्रज्ञौ येन ज्ञानेन विषयीक्रियेते क्षेत्रम् अथवा क्षेत्रज्ञः एतयोः द्वयोः अपि ज्ञानं केन ज्ञानेन भवति तदेव यथार्थज्ञानम् अथवा सम्यक् ज्ञानम् इति भगवतः अभिप्रायः। तत् पुनः भाष्ये वदति, ननु सर्वक्षेत्रेषु एकः एव ईश्वरो न अन्यः तद्व्यतिरिक्तो भोक्ता विद्यते चेत् ततः ईश्वरस्य संसारित्वं प्राप्तम्। ईश्वर व्यतिरेकेण वा संसारिणः अन्यस्य अभावात् संसाराभाव प्रसंगः तच्च उभयम् अनिष्टम्। बद्ध मोक्ष तद्वेदुश्शास्त्रार्थाख्य प्रसंगात् प्रत्यक्षादि प्रमाण विरोधात् च प्रत्यक्षेण तावत् सुख दुःख तद्वेदु लक्षण संसार उपलभ्यते। जगद्वैचित्र्योपा उपलब्धे च धर्माधर्म निमित्त संसार अनुमीयते। सर्वम् एतत् अनुपपन्नम् आत्मैश्वर्यैकत्वे। पूर्वपक्षे ते वदन्ति किल, शास्त्रस्य अध्ययनं वयं यदा कुर्मः तत्र पूर्वपक्षस्य अभिप्रायं स्वीकृत्य वदन्ति। तत्र पूर्वपक्षी किं वदति? सर्वक्षेत्रेषु भोक्तृरूपेण ईश्वरः एव अस्ति, तद् विना अन्यत् किमपि नास्ति इति वदति चेत् ईश्वरः अपि तेन कारणेन एव ईश्वरः अपि संसारेण सह सम्बन्धितः भवति। ईश्वरतः भिन्नः अन्यः संसारः नास्ति चेत् नास्ति इति भविष्यति किल। तेन कारणेन एतद् द्वयमपि स्वीकार्यं नास्ति। कारणं किं? बन्धं मोक्षं। तस्य कारणं किम् इति यद् शास्त्रं वदति तद् निरर्थकं भविष्यति इति कारणेन तद् केवलं न, प्रत्यक्षम् अप्रत्यक्षं तदपि विरोधः भवति। अथवा सुखं दुःखं तयोः कारणं तयोः हेतुः, तस्य कारणं किमस्ति? संसारं। तद् अस्माकं कृते अनुभववेद्यमस्ति खलु, वयम् अनुभवामः। अस्मिन् लोके विचित्रतां
वयं पश्यामः धर्म अधर्म निमित्तं यद् संसारमस्ति तदपि वयम् अवगन्तुं शक्नुमः। आत्मा ईश्वरः द्वयमपि एकमेव अस्ति चेत् एतस्य सर्वस्य विरुद्धं भवति किल इति पूर्वपक्षी पृच्छति। सर्वं समानम् अस्ति चेत् कथं धर्म भवति अधर्म भवति? तयोः मध्ये कः भेदः? सुखं दुःखं तस्य हेतुः तस्य कारणं किं भवति इत्यादि प्रश्नान् ते पृच्छन्ति। तत्र किं वदति? न ज्ञानाज्ञानयोः अन्यत्वेन उपपत्तेः। तस्य समाधानरूपेण वदति तत् सम्यक् नास्ति। ज्ञानम् अज्ञानम् एतद् द्वयमपि भिन्नमस्ति इति कारणेन एतादृश विपरीत ज्ञानं तत्र न भवति। ज्ञानं भिन्नम् अज्ञानं भिन्नम् इति अस्ति इति कारणेन धर्म अधर्म विषये अथवा सुख दुःख विषये यद् प्रत्यक्ष अप्रत्यक्ष विषये सर्वं यद् दृश्यते तत् सर्वं न भविष्यति। एकम् अज्ञानमस्ति, अन्यद् ज्ञानमस्ति। एकम् अविद्या इति वदति, अन्यद् विद्या इति वदति। एतद् द्वयमपि विपरीतलक्षणयुक्तमस्ति इति श्रुतिमध्ये भवति। एतत् सर्वं वयं दृष्टवन्तः। उपनिषत् मध्ये वदति विद्या अविद्या द्वयोः फलमपि विपरीतमस्ति। एकं मोक्षमस्ति, विद्यायाः अविद्यायाः भोगमस्ति। एतदपि श्रुतिमध्ये वदति। एकस्य श्रेयः अस्ति, अन्यस्य प्रेयः अस्ति। तेन कारणेन कठोपनिषत् मध्ये वदति किं वदति? विद्यायाः लक्ष्यं किमस्ति? मोक्षम्। अविद्यायाः लक्ष्यं भोगमेव अस्ति इति कठोपनिषत् मध्ये वदति। दूरमेते विपरीते विशुचि अविद्याया च विद्येति ज्ञाता यथा च तयो विद्या विद्या विषयोः फलभेदः अपि विरुद्धो निर्दिष्टः। श्रेयश्च प्रेयश्च इति विद्याविषयः। श्रेयः प्रेयः तु अविद्याकार्यम् इति। द्वयमपि उपनिषत् मध्ये स्पष्टतया उक्तमस्ति इति उक्त्वा अग्रे वदति तथा च व्यासः भगवान् व्यासः अपि महाभारते एतद् वदति किं द्वाविमावध पन्थानौ महाभारते अस्ति एतद् इमौ द्वावेव पन्थानौ मार्गद्वयम् एव अस्ति इत्यादि इह चे द्वे निष्ठे उक्ते तत्र द्वयम् उक्तमस्ति। महाभारते शान्तिपर्वे मार्गद्वयमपि प्रतिपादितमस्ति। एतद्द्वयमेव अस्ति। तस्मात् द्विविधनिष्ठायाः विषये अत्रापि वदति। भगवद्गीतायामपि वदति अविद्या च सह कार्येण विद्यया हातव्या इति श्रुतिस्मृतिन्यायेभ्यः अवगम्यते। श्रुति न्यायतः, श्रुति इत्युक्ते वेद अथवा उपनिषदादयः, स्मृति इत्युक्ते पुराणानि अथवा इतिहासम् एतत् सर्वम्। अप महाभारततः अपि उदाहरणं दत्तमस्ति, कठोपनिषत्तः अपि उदाहरणं दत्तमस्ति। श्रुति स्मृति इत्यादि स्थानद्वये अपि विद्या अविद्या एतयोः फलम् एतत् सर्वं स्पष्टतया उक्तमस्ति। श्रुतयः तावत् इह चेदवेदीदत सत्यमस्ति न चेदिहावेदीन् महती विनष्टि। एतत् केनोपनिषत् मध्ये अस्ति। तमेवं विद्वान् अमृत इह भवति नान्यः पन्था विद्यते अयनाय। श्वेताश्वतरोपनिषत् मध्ये अस्ति। एतद् वयं
बहुत्र श्रुतवन्तः एतद् वाक्यं श्वेताश्वतरं मध्ये यदस्ति नान्यपन्था विद्यते अयनाय विद्वान् न बिभेदि कृतञ्चन तैत्तिरीयोपनिषत् मध्ये एतत् सर्वम् अपि वयं यदा पश्यामः तत्र सर्वत्र स्पष्टतया उक्तमस्ति। अनन्तरं पुनः अपि शाङ्करभाष्ये यद् उक्तवन्तः वयं तत् सर्वं तस्मिन् दिने पठितवन्तः। अनन्तरम् उक्त्वा कुत्र नयति इत्युक्ते एतत् सर्वमपि एकमेव अस्ति, किन्तु द्विविधं किमर्थम् अवगच्छामः? विद्या अविद्या इति द्विविध कारणेन एव इति स्पष्टीक्रियते। इतोपि यथेष्टं तस्य शाङ्करभाष्यम् अस्ति, तद् पूर्णतया वयं कदापि पश्यामः, नो चेत् अग्रिमश्लोकस्य अध्ययनं न भवति। अन्ततो गत्वा किं वदति इत्युक्ते तस्मिन् श्लोके यदुक्तम् इदं शरीरम् इत्यादि श्लोकेषु क्षेत्रसम्बन्धिनः यदस्ति तद् संक्षेपेण तत् क्षेत्रं किम् इति तत्र वदति। पुनः अपि अस्मिन् श्लोके तत् क्षेत्रं यच्छयादृक् यद्विकारी यतश्च यत् सचयो यत् प्रभावश्च तत्समासेन मे शृणुः। तत्क्षेत्रं यच्छयादृक् यद्विकारी यतश्च यत् सचयो यत्प्रभावश्च तत्समासेन मे शृणु। पुनः अपि एकवारं वयं पठामः। यत् क्षेत्रं तच्च यादृक् यद्विकारी यतश्च यत् सचयो यत्प्रभावश्च तत्समासेन मे शृणु। तत्क्षेत्रं तत् क्षेत्रं यच्छ यत् च यादृक् च यादृक् च यद्विकारी यद्विकारी यतः च तत् यतश्च यत् यतः च यत् सचयो सः च यः यत्प्रभावश्च यत्प्रभावः च तत्समासेन मे शृणु। पदानि कानि? तत् क्षेत्रं यत् च यादृक् च यद्विकारी यतः च यत् सः च यः यत्प्रभावः च तत्समासेन मे शृणु। पदार्थः तत्क्षेत्रम् इत्युक्ते तद् शरीरम् इत्यर्थः। यत् पूर्वम् उक्तं तादृश शरीरं तत् शरीरं यत् च यत् स्वरूपं यत् च तत्र किम् अस्ति? यत् स्वरूपं यत् तत् शरीरं यत् स्वरूपं यादृक् च यत् धर्मविशिष्टं च यादृक् इत्युक्ते यद् धर्मविशिष्टं च अत्र तादृशः अर्थः स्वीकरणीयः। यद् विकारी यैः विकारैः युक्तं विकारी अस्ति तद् शरीरं यैः विकारैः युक्तं यतः च यत् यादृक् यादृक्षात् हेतोः केन कारणेन यादृशात् हेतोः जायते। सः च यः सः यः
യത് പ്രഭാവഃ ച യാദൃശ പ്രഭാവ വിശിഷ്ടഃ തത് സമാസേന തത് സംക്ഷേപേണ മേ മതഃ ഇതി മമ അഭിപ്രായഃ. അന്വയഃ ബഹു സ്ഥാനേഷു യത് തത് ഇതി അസ്തി. യഥാ അന്വയം വയം കുർമഃ തദാനീം തസ്യ അർത്ഥാവഗമനം ഭവിഷ്യതി. യത് ക്ഷേത്രം തത് ക്ഷേത്രം ച അല്ല തത് ക്ഷേത്രം യത് ച യാദൃക് ച യത് വികാരി യതഃ ച യത് സഹ ച യഃ യത് പ്രഭാവഃ ച തത് സമാസേന മേ ശൃണു. തത് സമാസേന മേ ശൃണു. കിം തത് ക്ഷേത്രം യച്ച യാദൃക് ച യത് വികാരി യതഃ ച യത് സഹ ച യഃ യത് പ്രഭാവഃ ച തത് സമാസേന ശൃണു. കിം ശൃണു ഇതി വദതി? സാമാന്യഃ അർത്ഥഃ ഏഷഃ അസ്തി. തക്ഷേത്രം യച്ച യാദൃക് ച യദ്വികാരി യതശ്ച യത് സ ച യോ യത് പ്രഭാവശ്ച തത് സമാസേന മേ ശൃണു. ഇത്യുക്തെ കിം ക്ഷേത്രസ്യ കിം സ്വരൂപം തത് ക്ഷേത്രം കിം അസ്തി ഇതി വദതി. ക്ഷേത്രസ്യ കിം സ്വരൂപമസ്തി? കീദൃശാശ്ച ധർമാഃ തത്ര സന്തി യാദൃശ്ച യത് വികാരി. ഇത്യുക്തെ കീദൃശാശ്ച ധർമാഃ കസ്യ ക്ഷേത്രസ്യ തത്ര സന്തി ഇതി പ്രശ്നഃ. വികാര കാരണീഭൂത അംശാഃ അഥവാ അംശഃ കേ? വികാര കാരണീഭൂതാഃ അംശാഃ അഥവാ അംശഃ കേ? യസ്മാത് കസ്മാത് ഇദം ജായതേ തഥാ അസ്യ ക്ഷേത്രസ്യ കിം സ്വരൂപം. ഏതത് ക്ഷേത്രം അസ്തി കില. ക്ഷേത്ര ക്ഷേത്രജ്ഞയോഃ ഭേദഃ ഏവ അത്ര വദതി. ശരീരസ്യ ആത്മനഃ ച. ശരീരസ്യ ക്ഷേത്രസ്യ കസ്മാത് ഇദം ജായതേ കുതഃ ഭവതി തഥാ അസ്യ ക്ഷേത്രസ്യ കിം സ്വരൂപം. ക്ഷേത്രസ്യ സ്വരൂപം കിം? കീദൃശാശ്ച ധർമാഃ തസ്മിൻ സന്തി. ക്ഷേത്രസ്യ ധർമാഃ കേ? തദിദം സർവമപി സംക്ഷേപേണ കഥയാമി ശൃണു. ക്ഷേത്രജ്ഞയോഃ സ്പഷ്ടീകരണായ അവഗമനായ ദ്വയോഃ അപി സ്വരൂപസ്യ വർണ്ണനാം കുർവന്തി. ഇദാനിം ക്ഷേത്രം കിമിതി അവഗച്ഛാമഃ ചേത് തദ് വിനാ യത് അസ്തി തദേവ ക്ഷേത്രജ്ഞഃ ഇതി ബോധയിതും ശക്യത്തെ. തേന കാരണേന ക്ഷേത്രം കിമിതി പ്രഥമതയാ അത്ര വിവൃണോതി. ക്ഷേത്രസ്യ കിം സ്വരൂപമസ്തി? കീദൃശാശ്ച ധർമാഃ തത്ര സന്തി വികാര കാരണീഭൂതാഃ അംശാഃ കേ സന്തി തത്ര കസ്മാത് ഇദം ജായതേ തഥാ അസ്യ ക്ഷേത്രസ്യ കിം സ്വരൂപമസ്തി കീദൃശാശ്ച ധർമാഃ തസ്മിൻ സന്തി തദിദം സർവമപി സംക്ഷേപേണ കഥയാമി ശൃണു ഇതി ഭഗവാൻ വദതി. ശ്ലോക പഠനെ അർത്ഥാവഗമനം ഭവതി വാ ഇതി പശ്യതു. തക്ഷേത്രം യച്ച യാദൃക് ച യദ്വികാരി യതശ്ച യത് സ ച യോ യത് പ്രഭാവശ്ച തത് സമാസേന മേ ശൃണു. തത്സർവം അഹം വിവൃണോമി ഇതി ഉക്ത്വാ തസ്യ വിവരണം കരോതി. തസ്യ ഭാഷ്യം അപി വയം പശ്യാമः. അധികതയാ നാസ്തി, കിഞ്ചിദേവ തസ്യ ഭാഷ്യമസ്തി. തദാപി ഏകവാരം പശ്യാമः. തത്ര ഭഗവാൻ കിം കരോതി? യത് നിർദ്ദിഷ്ടം ഇദം ശരീരം ഇതി 13 അധ്യായേ പ്രഥമ ശ്ലോകേ ഉക്തം കില.
इदं शरीरम् इत्येव आरब्धमस्ति अत्र भाष्ये वदति यद् अत्र इदं शरीरम् इति निर्दिष्टम् इति तद् तच्छब्देन परामृश्यति अत्र तच्छब्देन किं वदति शरीरम् अथवा क्षेत्रं किम् इति वदति तत्क्षेत्रं यच्च यादृच्छ अत्र वदति यत् शब्देन शरीरस्य विषये वदति यद् निर्दिष्टम् इदं शरीरं तद् केन शब्देन वदति तत् शब्देन वदति यत् च इदं निर्दिष्टं क्षेत्रं तद् यादृक् यादृशं स्वकीयैः धर्मैः च शब्दः समुच्चयार्थः यत् विकारी यो विकारः अस्य अस्ति यद् विकारी विकारी इति पदस्य अर्थः अत्र स्पष्टः भवति कथं भाष्ये वदति यो विकारः यस्य तत् विकारी यद् विकारी इति वदति यतो यस्मात् च यत् कार्यम् उत्पद्यते इति वाक्यशेषः अत्र यत् तत् इति वदति किल तत् इति कथनेन क्षेत्रं कथं भवति तस्य गुणाः के कीदृशविकाराः भवन्ति कुतः केन कारणेन तस्य उत्पत्तिः भवति तद् सर्वमपि क्षेत्रेण सह योजयति शाङ्करभाष्ये वदति यत् च इदं निर्दिष्टं क्षेत्रं तद् यादृक् यादृशं स्वकीयैः धर्मैः च शब्दः समुच्चयार्थः तद् विकारी यो विकारः यस्य तद् यद्विकारी यतो यस्मात् च यत् कार्यम् उत्पद्यते इति वाक्यशेषः पुनः किं वदति सः च यः क्षेत्रज्ञो निर्दिष्टः सः यत् प्रभावो ये प्रभावाः उपाधिकृताः शक्तयो यस्य सः यत् प्रभावः च तद् क्षेत्रज्ञयोः याथात्म्यं यथाविशेषं समासेन संक्षेपेण मे मम वाक्यतः शृणु श्रुत्वा अवगच्छतु इत्यर्थः श्रुत्वा अवधारय इत्यर्थः किं वदति अत्र प्रथमं तत् यत् इति पदद्वयम् अस्ति किल तत्र एकपदेन किं वदति क्षेत्रम् इति वदति अन्यपदेन क्षेत्रज्ञः इति वदति पश्यतु सः च यः क्षेत्रज्ञो निर्दिष्टः प्रथमं क्षेत्रं किमिति उक्तं यत् च इदं निर्दिष्टं क्षेत्रम् इति उक्तं प्रथमम् अनन्तरं किं वदति सः च यः क्षेत्रज्ञो निर्दिष्टः सः यत् प्रभावो ये प्रभावाः उपाधिकृताः शक्तयोः यस्य सः यत् प्रभावः च तत्र किमस्ति क्षेत्रज्ञम् इति उक्त्वा तदपि कुत्र अस्ति 13 अध्याये अस्मिन् अध्याये प्रथमश्लोके क्षेत्रं किम् इति उक्तं क्षेत्रज्ञः कः इति उक्तं तस्य प्रभावः उपाधिकृतशक्तयः तस्य क्षेत्रज्ञस्य क्षेत्रस्य यथार्थ स्वभावं कथं भवति तद् सर्वं संक्षिप्त रूपेण अहम् अत्र वदामि इति भगवान् वदति क्षेत्रं किं क्षेत्रज्ञः कः इति तस्य लक्षणसहितं संक्षिप्त रूपेण तत् समासेन मे शृणु अत्र अहं विवरणं करोमि इति वदति अनन्तरमपि भाष्ये वदति तद् क्षेत्रज्ञयोः
याथात्म्यं विवक्षितं स्तौति श्रोतृबुद्धि प्ररोचनार्थम् किमर्थं वदति इति वदति तत् क्षेत्रक्षेत्रज्ञयोः याथात्म्यं श्रोतुम् अभिरुचिवर्धनार्थं श्रोतुम् इच्छायाः वर्धनार्थं किं श्रोतुं क्षेत्रस्य क्षेत्रज्ञयोः यथार्थ स्वरूपं श्रोतृबुद्धि प्ररोचनार्थम् इत्युक्ते श्रोतॄणां बुद्धि यदस्ति तस्य अभिरुचि वर्धनार्थम् अत्र विवृणोमि इति भगवान् वदति इत्येव शाङ्करभाष्ये भगवत्पादैः उक्तम्। इदानीं वयम् अग्रिमश्लोकं प्रति गच्छामः। अत्र किं वदति अस्मिन् श्लोके तत्क्षेत्रं यच्च यादृक् च यद्विकारी यतश्च यत् स च यो यत्प्रभावश्च तत्समासेन मे शृणु। सर्वमपि अहं संक्षेपेण अत्र कथयामि तद् भवान् शृणोतु। किं संक्षेपेण वदामि क्षेत्रस्य स्वरूपं किं कीदृशः धर्मः तस्य भवति तत्र विकार अंशाः तस्य भिन्न भिन्न विभिन्न रूपाणि कथम् आगच्छन्ति विकार कारणीभूताः अंशाः के केन कारणेन एतत् सर्वं भवति तथा एतस्य क्षेत्रस्य स्वरूपं किम् इत्यादि कार्याणि अहम् अत्र विवरणं करोमि। शाङ्करभाष्ये उक्तं किमर्थम् एतस्य विवरणं करोमि यः एतत् शृणोति तस्य अभिरुचिवर्धनार्थम् एतत् अवगन्तुम् एव एतत् वदति इत्युक्त्वा अग्रिमश्लोकं वयं पश्यामः। ऋषिभिर्बहुधा गीतं छन्दोभिर्विविधैः पृथक् ब्रह्मसूत्रपदैश्चैव हेतुमद्भिर्विनिश्चितैः। पश्यतु श्लोकम् एकवारमपि पठामः। ऋषिभिर्बहुधा गीतं छन्दोभिर्विविधैः पृथक् ब्रह्मसूत्रपदैश्चैव हेतुमद्भिर्विनिश्चितैः। सर्वे मिलित्वा पठामः। ऋषिभिर्बहुधा गीतं छन्दोभिर्विविधैः पृथक् ब्रह्मसूत्रपदैश्चैव हेतुमद्भिर्विनिश्चितैः। अत्र किं वदति ऋषिभिः बहुधा ऋषिभिर्बहुधा ऋषिभिः बहुधा गीतं तैः बहुधा उक्तम् इत्यर्थः। ऋषिभिः बहुधा गीतं छन्दोभिः विविधैः पृथक् ब्रह्मसूत्रपदैः च एव। ब्रह्मसूत्रपदैश्चैव कथं पदच्छेदः ब्रह्मसूत्रपदैः च एव हेतुमद्भिर्विनिश्चितैः हेतुमद्भिः विनिश्चितैः। पदानि कानि ऋषिभिः बहुधा गीतं छन्दोभिः विविधैः पृथक् ब्रह्मसूत्रपदैः च एव हेतुमद्भिः विनिश्चितैः। किमस्ति ऋषिभिः पुरातन काले ये मुनयः आसन् ये ऋषयः आसन् के वसिष्ठादिभिः वसिष्ठः आरभ्य सर्व
विध ऋषीणां विषये अत्र उल्लेखनं करोति वसिष्ठादिभिः बहुधा ते कथम् उक्तवन्तः बहुप्रकारैः एकप्रकारेण न बहुप्रकारैः गीतं गीतम् इत्युक्ते उक्तं प्रतिपादितं तैः ऋषिभिः वसिष्ठादिभिः बहुप्रकारैः प्रतिपादितम् अथवा छन्दोभिः छन्दः इत्युक्ते वेदः वेदैः विविधैः नानाविधैः पृथक् पार्थक्येन इत्युक्ते पृथक् पृथक् इत्यर्थः तैः वेदैः उक्तं विविधैः नानाविधैः पार्थक्येन वेदैः यदुक्तं ऋषिभिः बहुधा यद् गीतं ब्रह्मसूत्रपदैः इत्युक्ते उपनिषद्वाक्यैः यदुक्तं हेतुमद्भिः युक्तियुक्तैः विनिश्चितैः निर्णितैः किमस्ति विविधैः अन्वयः विविधैः छन्दोभिः ऋषिभिः हेतुमद्भिः विनिश्चितैः ब्रह्मसूत्रपदैः च एव बहुधा पृथक् गीतम् एतद् पृथक् बहुधा बहुषु स्थानेषु एवम् उक्तमस्ति ऋषिभिः उक्तमस्ति वेदेषु वयं द्रष्टुं शक्नुमः ब्रह्मसूत्रादिभिः वयं द्रष्टुं शक्नुमः अथवा उपनिषत् मध्ये अपि वयं श्रुति मध्ये अनन्तरं स्मृति मध्ये अस्ति इति पृथक् पृथक् कुत्र कुत्र केन उक्तम् इत्यादि विवरणं करोति पश्यतु ऋषिभिर्बहुधा गीतं छन्दोभिर्विविधैः पृथक् ब्रह्मसूत्रपदैश्चैव हेतुमद्भिर्विनिश्चितैः तात्पर्यं किमस्ति सः अयं क्षेत्रसम्बन्धी क्षेत्रज्ञसम्बन्धी च विषयः यद्यपि वसिष्ठादिभिः ऋषिभिः नित्यनैमित्तिककाम्यकर्मप्रतिपादकैः वेदैः युक्तियुक्तैः उपक्रमोपसंहार पर्यालोचनेन एकार्थकत्वेन निर्णितैः ब्रह्मसूत्रैः उपनिषद्वाक्यैः च ध्यानधारणादिविषयत्वेन पृथक् पृथक् एव निरूपितः तदापि संक्षेपेण कथयामि गीतायां भगवान् अर्जुनं बोधयति एतत् पूर्वमेव स्पष्टरीत्या ऋषिभिः उक्तमस्ति कुत्र उक्तमस्ति वेदेषु सन्ति उपनिषत्सु सन्ति पुराणेषु सन्ति तत्र सर्वत्र पृथक् एतत् सर्वं स्पष्टीकृतवन्तः सन्ति तत् सर्वम् अत्र भवतः अवगमनाय अहम् अत्र संक्षेपरूपेण कथयामि इति तस्य तात्पर्यम् तत्र अपि वयं भाष्यं दृष्ट्वा अग्रे गच्छामः क्षेत्रज्ञतत्त्वं बहुषु स्थानेषु ऋषिभिः वर्णितमस्ति कुत्र वेदवाक्येषु युक्तियुक्तरूपेण निश्चयरूपेण उपनिषत् वाक्येषु ब्रह्म किम् इति आत्मा किम् इति स्पष्टीकृतमस्ति शाङ्करभाष्यं ऋषिभिर्बहुधा गीतं तत्र भाष्ये अस्ति ऋषिभिः इत्युक्ते वसिष्ठादिभिः बहुधा बहुप्रकारं गीतम् इत्युक्ते कथितं छन्दोभिः छन्दांसि ऋगादीनि तैः छन्दोभिः ऋगादीनि इत्युक्ते ऋक् यजुः सामम् अथर्वम् इत्यादि वेदेषु तदेव छन्दोभिः विविधैः नानाभावैः
विविधैः इत्युक्ते किं नानाभावैः नानाप्रकारकैः पृथक् विवेकतो गीतम् एतत् सर्वं स्पष्टीकरणाय पृथक् ज्ञानाय तत्र उक्तमस्ति कुत्र वसिष्ठादिभिः ऋषिभिः बहुप्रकारं कथितं छन्दोभिः ऋगादि इत्युक्ते ऋगादीनि छन्दोभिः तैः छन्दोभिः विविधैः नानाभावैः नानाप्रकारैः पृथक् उक्तमस्ति इति शाङ्करभाष्ये किञ्च तद् किम् इति अपि भाष्ये भगवान् वदति कुत्र कुत्र वेदेषु उक्तमस्ति कुत्र कुत्र उपनिषत्सु उक्तमस्ति किञ्च ब्रह्मसूत्रपदैः च एव ब्रह्मणः सूचकानि वाक्यानि ब्रह्मसूत्राणि ब्रह्मसूत्रम् इत्युक्ते किम् ब्रह्मणः सूचकानि वाक्यानि ब्रह्म विषये सूचयति तादृशानि वाक्यानि एव ब्रह्मसूचकानि इत्युक्ते ब्रह्मसूत्रपदानि एव ब्रह्मसूत्रपदैः ब्रह्मं किम् इति सूचयति किल तादृशपदमेव ब्रह्मसूत्रपदम् तद् वेदेषु सन्ति ब्रह्मणः सूचनकानि वाक्यानि ब्रह्मसूत्राणि तैः पद्यते गम्यते ज्ञायते ब्रह्म इति तानि पदानि उच्यन्ते तैः एव च क्षेत्रक्षेत्रज्ञयोः याथात्म्यं गीतम् इति अनुवर्तते आत्मेत्येवोपासिता बृहदारण्यक उपनिषत् मध्ये आत्मेत्येवोपासीत इत्यादिभिः ब्रह्मसूत्रपदैः आत्मा ज्ञायते हेतुमद्भिः युक्तियुक्तैः विनिश्चितैः निस्संशयरूपैः निश्चित प्रत्ययोत्पादकैः इत्यर्थः इति ब्रह्मसूत्रम् स्तुत्या अभिमुखीभूयाय अर्जुनाय आह तदपि ब्रह्मसूत्रे भगवान् वदति एतादृश स्तुति कोण्ड स्तुत्या एतादृश स्तुत्या स्तुति कारणेन तस्य श्रद्धा कुत्र अभवत् अर्जुनस्य भगवती तस्य पूर्ण श्रद्धा अभवत् तदपि वदति ब्रह्मसूत्र अत्र ब्रह्मसूत्र न शाङ्करभाष्ये किम् उक्तमस्ति ब्रह्मसूत्रपदेषु इत्युक्ते ब्रह्म किमिति सूचयति किल तादृशपदेषु तदेव ब्रह्मसूत्रपदम् तादृशपदैः उक्तमस्ति तेनैव क्षेत्रक्षेत्रज्ञयोः विवेकः भवति यदार्थ स्वरूपस्य विषये क्षेत्रक्षेत्रज्ञयोः यदार्थ स्वरूपस्य विषये तत्र वदति उदाहरणार्थं बृहदारण्यक उपनिषत् मध्ये आत्मा एव उपासितव्यः इति वदति किल आत्मा तदेकमेव उपासनार्हाः इति वदति तेन वाक्येन ब्रह्म किमिति आत्मा किमिति स्पष्टीकरोति इत्यादि ब्रह्मसूचकपदैः दृढबोधः यदा भवति संशयं विना यः बोधः भवति तदर्थम् एव एतादृश पदानि स्वीकृत्य अत्र उदाहरणरूपेण भाष्ये शाङ्करभाष्ये ददाति पुनः अपि भाष्यम् एकवारं पठामि पश्यतु किञ्च ब्रह्मसूत्रपदैः च एव ब्रह्मणः सूचकानि वाक्यानि ब्रह्मसूत्राणि तैः पद्यते गम्यते ज्ञायते ब्रह्म इति तानि पदानि उच्यन्ते तैः एव च क्षेत्रक्षेत्रज्ञयोः याथात्म्यं गीतम् इति अनुवर्तते उदाहरणत्वेन किं वदति आत्मेत्योवोपासीत बृहदारण्यक उपनिषत् मध्ये इत्यादिभिः
ब्रह्मसूत्रपदैः आत्मा ज्ञायते हेतुमद्भिः युक्तियुक्तैः विनिश्चितैः निस्संशयरूपैः निश्चितप्रत्ययोत्पादकैः इत्यर्थः। आहत्य तस्य श्लोकस्य सामान्य अवगमनम् अभवत् इति चिन्तयामि। यः अयं क्षेत्रसम्बन्धी क्षेत्रज्ञसम्बन्धी च विषयः यद् वसिष्ठादिभिः ऋषिभिः नित्यनैमित्तिक कर्म प्रतिपादकैः वेदैः, वेदे किमुक्तमस्ति? नित्यकर्म नैमित्तिककर्म एतत् सर्वं सूचितमस्ति। तादृशेषु वेदेषु अनन्तरम् उपनिषत्सु उपक्रमोपसंहारपर्यालोचनेन एकार्थकत्वेन निर्णीतैः ब्रह्मसूत्रैः उपनिषद्वाक्यैः च ध्यानधारणादिविषयत्वेन पृथक् पृथक् च निरूपितः। तद् अहम् अत्र संक्षेपेण वदामि इत्यर्थः। यद् उपनिषत्सु यद् वर्णितमस्ति तद् अहं संक्षेपेण पृथक् पृथक् अत्र वर्णयामि इति अर्थः। कुत्र उक्तमस्ति इत्येव अस्मिन् श्लोके अस्ति। ऋषिभिर्बहुधा गीतं छन्दोभिर्विविधैः पृथक् ब्रह्मसूत्रपदैश्चैव हेतुमद्भिर्विनिश्चितैः। यत्र यत्र एतादृशं सर्वम् उक्तमस्ति प्रतिपादितमस्ति ऋषिणः पूर्वम् उक्तवन्तः वेदेषु यदस्ति उपनिषत्सु यदस्ति तत्सर्वं संशय विना स्पष्टीकरणाय अहं संक्षेपेण अत्र कथयामि इति भगवान् अर्जुनं बोधयति। अग्रिमश्लोकं पश्यामः चेत् समापयितुं न शक्नुमः, तस्मात् वयम् अग्रिमसप्ताहे पठामः। अद्य श्लोकद्वयं पठितवन्तः, भाष्यम् अपि पश्यामः इति कारणेनैव अधिकसमयः आवश्यकः भवति। भाष्यपठनेन भवतां प्रयोजनम् अस्ति वा नास्ति वा इति भवन्तः अत्र वदतु अथवा अत्र सूचयन्तु। नो चेत् वयं भाष्यं विनापि अग्रे गन्तुं शक्नुमः। भाष्यस्य विषय एकैकपदं स्पष्टीकरोति, तदर्थमेव भाष्यस्य आवश्यकता अस्ति। वस्तुतया ब्रह्म किम् इति अथवा आत्मा इति वदति किल, तत् किम् इति वयं न जानीमः। क्षेत्रज्ञविषये तत् कथम् अवगच्छामः? यथार्थज्ञानं कदा भवति तदा एव तस्य अवगमनं भवति। यथार्थज्ञानं भवति चेत् पुनः अज्ञानं न भवति किल। अज्ञानकारणेन एव एतत् सर्वम् अस्ति इति भाति। अत्र पृथक् पृथक् सर्वमपि वयं पश्यामः। तस्मिन् स्थाने स्थित्वा आत्मविषये कथं वयं ज्ञानं प्राप्नुमः? तद् कष्टकरमस्ति। किन्तु वेदेषु अथवा ऋषिणः अथवा उपनिषत्सु सर्वं यद् उक्तमस्ति तद् स्पष्टीकर्तुम् अहम् अत्र प्रयत्नं करोमि, तेन भवता अवगन्तुं शक्यते इति भगवान् उक्त्वा एव क्षेत्रं किं, क्षेत्रज्ञः कः इति विवरणार्थं प्रयत्नं करोति। वयमपि अवगमनार्थं प्रयत्नं कुर्मः। भवतु, अद्य वयम् अत्र समापयामः। शान्तिमन्त्रम् उक्त्वा सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ओम शांति शांति शांतिः। नमस्कार। शुभरात्रिः। धन्यवादः। शाङ्करभाष्य सहितं पठनीयं वा अथवा शाङ्करभाष्यं विना? सम्यक् अस्ति, चिन्ता नास्ति। समीचीनम्। उत्तमम्।
मम स्वयं अवश्यमेव भाष्येन सह मम मनसि बाधि यदा शाङ्करभाष्यं पठामः किञ्चित् अधिकं तद् कठिनं जायमानम् अस्ति वा इति तद् तस्य भाषा शैली एव वस्तुतया यद् ज्ञातव्यमस्ति तद् स्पष्टीकर्तुं भाष्यपठनम् उत्तममेव तदर्थमेव वयं भाष्यमपि पश्यामः भवतु एवमेव अग्रे गच्छामः धन्यवादः। महान् सन्तोषः धन्यवादः धन्यवादः महोदय। धन्यवादः धन्यवादः प्रणमामि धन्यवादः महोदय। धन्यवादः अग्रे मिलामः। मिलामः स्थगय